विश्वकर्मा स्तुतिः। पञ्चवक्त्रं जटाजूटं पञ्चादशविलोचनं सद्यो जाताननं श्वेतं वामदेवं तु कृष्णकम् अघोरं रक्तवर्णं तत् पुरुषं पीतवर्णकम् ईशानं श्यामवर्णं च शरीरं हेमवर्णकम् दशबाहुं महाकायं कर्णकुण्डलमण्डितम् पीताम्बरं पुष्पमाला नागयज्ञोपवीतनं रुद्राक्षमालभरणं व्याघ्रचर्मोत्तरीयकम् अक्षमालां च पद्मं च नागशूलपिनाकिनं डमरुं वेणां वाणं च शङ्खचक्रकरान्वितं कोटिसूर्यप्रतीकाशं सर्वजीवदयापरं देवदेवं महादेवं विश्वकर्म जगद्गुरुं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरैरपि सर्वविघ्नहरं देवं सर्वायज्ञाविवर्जितम् आहुं प्रजानां भक्तानामत्यन्तं भक्तिपूर्वकं सृजन्तं विश्वकर्माणं नमो ब्रह्महिताय च नमो ब्रह्महिताय च। विश्वकर्मा स्तुतिः। पञ्चवक्त्रं जटाजूटं पञ्चादशविलोचनं सद्यो जाताननं श्वेतं वामदेवं तु कृष्णकम् अघोरं रक्तवर्णं तत् पुरुषं पीतवर्णकम् ईशानं श्यामवर्णं च शरीरं हेमवर्णकम् दशबाहुं महाकायं कर्णकुण्डलमण्डितम् पीताम्बरं पुष्पमाला नागयज्ञोपवीतनं रुद्राक्षमालभरणं व्याघ्रचर्मोत्तरीयकम् अक्षमालां च पद्मं च नागशूलपिनाकिनं डमरुं वेणां वाणं च शङ्खचक्रकरान्वितम् कोटिसूर्यप्रतीकाशं सर्वजीवदयापरं देवदेवं महादेवं विश्वकर्म जगद्गुरुं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरैरपि सर्वविघ्नहरं देवं सर्वायज्ञाविवर्जितम् आहुं प्रजानां भक्तानामत्यन्तं भक्तिपूर्वकं सृजन्तं विश्वकर्माणं नमो ब्रह्महिताय च नमो ब्रह्महिताय च। विश्वकर्मा स्तुतिः। पञ्चवक्त्रं जटाजूटं पञ्चादशविलोचनं सद्यो जाताननं श्वेतं वामदेवं तु कृष्णकम् अघोरं रक्तवर्णं तत् पुरुषं पीतवर्णकम् ईशानं श्यामवर्णं च शरीरं हेमवर्णकम् दशबाहुं महाकायं कर्णकुण्डलमण्डितम् पीताम्बरं पुष्पमाला नागयज्ञोपवीतनं रुद्राक्षमालभरणं व्याघ्रचर्मोत्तरीयकम् अक्षमालां च पद्मं च नागशूलपिनाकिनं डमरुं वेणां वाणं च शङ्खचक्रकरान्वितम् कोटिसूर्यप्रतीकाशं सर्वजीवदयापरं देवदेवं महादेवं विश्वकर्म जगद्गुरुं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरैरपि सर्वविघ्नहरं देवं सर्वायज्ञाविवर्जितम्। आहुं प्रजानां भक्तानामत्यन्तं भक्तिपूर्वकं सृजन्तं विश्वकर्माणं नमो ब्रह्महिताय च। नमो ब्रह्महिताय च। विश्वकर्मा स्तुतिः। पञ्चवक्त्रं जटाजूटं पञ्चादशविलोचनं सद्यो जाताननं श्वेतं वामदेवं तु कृष्णकम् अघोरं रक्तवर्णं तत् पुरुषं पीतवर्णकम् ईशानं श्यामवर्णं च शरीरं हेमवर्णकम् दशबाहुं महाकायं कर्णकुण्डलमण्डितम् पीताम्बरं पुष्पमाला नागयज्ञोपवीतनं रुद्राक्षमालभरणं व्याघ्रचर्मोत्तरीयकम् अक्षमालां च पद्मं च नागशूलपिनाकिनं डमरुं वेणां वाणं च शङ्खचक्रकरान्वितं कोटिसूर्यप्रतीकाशं सर्वजीवदयापरं देवदेवं महादेवं विश्वकर्मजगद्गुरुं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरैरपि सर्वविघ्नहरं देवं सर्वायज्ञाविवर्जितम् आहुं प्रजानां भक्तानामत्यन्तं भक्तिपूर्वकं सृजन्तं विश्वकर्माणं नमो ब्रह्महिताय च। नमो ब्रह्महिताय च। विश्वकर्मा स्तुतिः। पञ्चवक्त्रं जटाजूटं पञ्चादशविलोचनं सद्यो जाताननं श्वेतं वामदेवं तु कृष्णकम् अघोरं रक्तवर्णं तत् पुरुषं पीतवर्णकम् ईशानं श्यामवर्णं च शरीरं हेमवर्णकम् दशबाहुं महाकायं कर्णकुण्डलमण्डितम् पीताम्बरं पुष्पमाला नागयज्ञोपवीतनं रुद्राक्षमालभरणं व्याघ्रचर्मोत्तरीयकम् अक्षमालां च पद्मं च नागशूलपिनाकिनं डमरुं वेणां वाणं च शङ्खचक्रकरान्वितं कोटिसूर्यप्रतीकाशं सर्वजीवदयापरं देवदेवं महादेवं विश्वकर्मजगद्गुरुं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरैरपि सर्वविघ्नहरं देवं सर्वायज्ञाविवर्जितम् आहुं प्रजानां भक्तानामत्यन्तं भक्तिपूर्वकं सृजन्तं विश्वकर्माणं नमो ब्रह्महिताय च। नमो ब्रह्महिताय च। विश्वकर्मा स्तुतिः। पञ्चवक्त्रं जटाजूटं पञ्चादशविलोचनं सद्यो जाताननं श्वेतं वामदेवं तु कृष्णकम् अघोरं रक्तवर्णं तत् पुरुषं पीतवर्णकम् ईशानं श्यामवर्णं च शरीरं हेमवर्णकम् दशबाहुं महाकायं कर्णकुण्डलमण्डितम् पीताम्बरं पुष्पमाला नागयज्ञोपवीतनं रुद्राक्षमालभरणं व्याघ्रचर्मोत्तरीयकम् अक्षमालां च पद्मं च नागशूलपिनाकिनं डमरुं वेणां वाणं च शङ्खचक्रकरान्वितं कोटिसूर्यप्रतीकाशं सर्वजीवदयापरं देवदेवं महादेवं विश्वकर्मजगद्गुरुं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरैरपि सर्वविघ्नहरं देवं सर्वायज्ञाविवर्जितम्। आहुं प्रजानां भक्तानामत्यन्तं भक्तिपूर्वकं सृजन्तं विश्वकर्माणं नमो ब्रह्महिताय च, नमो ब्रह्महिताय च। विश्वकर्मा स्तुतिः। पञ्चवक्त्रं जटाजूटं पञ्चादशविलोचनं सद्यो जाताननं श्वेतं वामदेवं तु कृष्णकम्। अघोरं रक्तवर्णं तत् पुरुषं पीतवर्णकम् ईशानं श्यामवर्णं च शरीरं हेमवर्णकम्। दशबाहुं महाकायं कर्णकुण्डलमण्डितं पीताम्बरं पुष्पमाला नागयज्ञोपवीतनं। रुद्राक्षमालभरणं व्याघ्रचर्मोत्तरीयकम् अक्षमालां च पद्मं च नागशूलपिनाकिनं। डमरुं वेणां वाणं च शङ्खचक्रकरान्वितं कोटिसूर्यप्रतीकाशं सर्वजीवदयापरं देवदेवं महादेवं विश्वकर्म जगद्गुरुं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरैरपि सर्वविघ्नहरं देवं सर्वायज्ञाविवर्जितम्। आहुं प्रजानां भक्तानामत्यन्तं भक्तिपूर्वकं सृजन्तं विश्वकर्माणं नमो ब्रह्महिताय च, नमो ब्रह्महिताय च। विश्वकर्मा स्तुतिः। पञ्चवक्त्रं जटाजूटं पञ्चादशविलोचनं सद्यो जाताननं श्वेतं वामदेवं तु कृष्णकम्। अघोरं रक्तवर्णं तत् पुरुषं पीतवर्णकम् ईशानं श्यामवर्णं च शरीरं हेमवर्णकम्। दशबाहुं महाकायं कर्णकुण्डलमण्डितं पीताम्बरं पुष्पमाला नागयज्ञोपवीतनं। रुद्राक्षमालभरणं व्याघ्रचर्मोत्तरीयकम् अक्षमालां च पद्मं च नागशूलपिनाकिनं। डमरुं वेणां वाणं च शङ्खचक्रकरान्वितं कोटिसूर्यप्रतीकाशं सर्वजीवदयापरं देवदेवं महादेवं विश्वकर्म जगद्गुरुं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरैरपि सर्वविघ्नहरं देवं सर्वायज्ञाविवर्जितम्। आहुं प्रजानां भक्तानामत्यन्तं भक्तिपूर्वकं सृजन्तं विश्वकर्माणं नमो ब्रह्महिताय च, नमो ब्रह्महिताय च। विश्वकर्मा स्तुतिः। पञ्चवक्त्रं जटाजूटं पञ्चादशविलोचनं सद्यो जाताननं श्वेतं वामदेवं तु कृष्णकम्। अघोरं रक्तवर्णं तत् पुरुषं पीतवर्णकम् ईशानं श्यामवर्णं च शरीरं हेमवर्णकम्। दशबाहुं महाकायं कर्णकुण्डलमण्डितं पीताम्बरं पुष्पमाला नागयज्ञोपवीतनं। रुद्राक्षमालभरणं व्याघ्रचर्मोत्तरीयकम् अक्षमालां च पद्मं च नागशूलपिनाकिनं। डमरुं वेणां वाणं च शङ्खचक्रकरान्वितं कोटिसूर्यप्रतीकाशं सर्वजीवदयापरं देवदेवं महादेवं विश्वकर्म जगद्गुरुं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरैरपि सर्वविघ्नहरं देवं सर्वायज्ञाविवर्जितम् आहुं प्रजानां भक्तानामत्यन्तं भक्तिपूर्वकं सृजन्तं विश्वकर्माणं नमो ब्रह्महिताय च नमो ब्रह्महिताय च। विश्वकर्मा स्तुतिः। पञ्चवक्त्रं जटाजूटं पञ्चादशविलोचनं सद्यो जाताननं श्वेतं वामदेवं तु कृष्णकम् अघोरं रक्तवर्णं तत् पुरुषं पीतवर्णकम् ईशानं श्यामवर्णं च शरीरं हेमवर्णकम् दशबाहुं महाकायं कर्णकुण्डलमण्डितं पीताम्बरं पुष्पमाला नागयज्ञोपवीतनं रुद्राक्षमालभरणं व्याघ्रचर्मोत्तरीयकम् अक्षमालां च पद्मं च नागशूलपिनाकिनं डमरुं वेणां वाणं च शङ्खचक्रकरान्वितं कोटिसूर्यप्रतीकाशं सर्वजीवदयापरं देवदेवं महादेवं विश्वकर्म जगद्गुरुं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरैरपि सर्वविघ्नहरं देवं सर्वायज्ञाविवर्जितम् आहुं प्रजानां भक्तानामत्यन्तं भक्तिपूर्वकं सृजन्तं विश्वकर्माणं नमो ब्रह्महिताय च नमो ब्रह्महिताय च। ॐ विश्वकर्माय नमः।